अस्मद्गुरुभ्यो नमः। सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। दर्शनं प्रथम विभागस्य एकादशवर्गीयस्य पाठ्यक्रमे पञ्चमः पाठः तत्र क्रमप्राप्तः समवायभागः समवायप्रकरणम् मूलं समवायस्त्वेक एव तत्र यावत् पाठितं तस्य पारायणं करोतु। समवायो नाम समवायो नाम कश्चित् पदार्थो विद्यते इति सांख्यैः पातञ्जलैः रामानुजीयैः अद्वैतवेदान्तिभिश्च न अङ्गीक्रियते। न्यायवैशेषिकनये तु समवायनामको द्रव्यगुणकर्मसामान्यविशेषे विलक्षणः कश्चित् भावपदार्थः इति स्वीक्रियते। अयं च पदार्थः समवायः कश्चित् भावपदार्थः इति स्वीक्रियते। एवम्। विलक्षणः भावपदार्थः इति चेत् वैलक्षण्यं कीदृशमिति चेत् सम्बन्धस्वरूपं। सम्बन्धरूपः कश्चन भावपदार्थः अङ्गीक्रियते इत्यभिप्रायः। अयञ्च पदार्थः मुनक अयं च पदार्थः सम्बन्धरूपः अतः एव उभयवृत्तिश्च। अयं पदार्थः सम्बन्धरूपः पदार्थः। सम्बन्धरूपत्वात् एषः पदार्थः उभयवृत्तिः इति चेत् सम्बन्धः इति चेत् प्रतियोगी अनुयोगी इति उभयं भवति खलु। उभयवृत्तिः इति सम्बन्धरूपत्वात् उभयवृत्तिः। यथा संयोगः उभयवृत्तिः तथा समवायः अपि उभयवृत्तिः। समवायः ययोः समवायः तयोः द्वयोः अपि समवायो भवति। यथा वस्त्ररूपयोः समवायः तदानीं वस्त्रेऽपि समवायोऽस्ति रूपेऽपि समवायोऽस्ति। रूपे विद्यमानः समवायः रूपसमवायः, वस्त्रे विद्यमानः समवायः वस्त्रसमवायः, तदेव द्रव्यसमवायः। अतः उभयवृत्तिश्च स च उत्पत्तिविनाशरहितः नित्यो वा। उत्पत्तिविनाशरहितः स एव खलु नित्यः, अतः नित्यो वा इत्युक्तम्। समवायः नित्यः, अत एव नित्यसम्बन्धः समवायः इत्युच्यते। अनित्यसम्बन्धः संयोगः, नित्यसम्बन्धः समवायः। समवायस्य लक्षणमेव किमिति चेत् नित्यसम्बन्धत्वं। नित्यसम्बन्धत्वं समवायस्य लक्षणम्। तर्कसङ्ग्रहे उक्तं वाक्यं नित्यसम्बन्धः समवाय इति। लक्षणं किं? नित्यत्वे सति सम्बन्धत्वं। नित्यत्वमात्रम् आकाशादावपि अस्ति, सम्बन्धत्वमात्रं संयोगे अपि वर्तते। अतः नित्यत्वे सति सम्बन्धत्वं, नित्यत्वे सति सम्बन्धत्वं संयोगेऽपि नास्ति आकाशेऽपि नास्ति, केवलं समवाये वर्तते। अतः लक्षणसमन्वयः। अयञ्च समवायः अयुतसिद्धवृत्तिः। सः समवायः कुत्र वर्तते? द्वयोः वर्तते, उभयोः वर्तते इत्युक्तम्। यस्मिन् समवायः वर्तते सः युतसिद्धः भवितुं नार्हति। युतसिद्धो भवितुमर्हति तत्र सम्बन्धो अस्ति चेत् सः संयोगः। युतसिद्धिः इति चेत् पृथक् सिद्धिः, पृथक् रूपेण सिद्धिः। यथा रूपम् एवञ्च वस्त्रम् एतदुभयमपि पृथक् सिद्धं न भवति।
युतं सिद्धं न भवति यत् तत् अयुतसिद्धं न युतसिद्धिः अयुतसिद्धिः किञ्चित् युतसिद्धिः न भवति युतं नाम जोड् जोड् इति चेत् द्वयं भवेत् द्वयम् इति सिद्धं न भवति एकम् इति भवति एकं वस्त्रं युतत्वेन रूपेण न भवति वस्त्रद्वयं भवति चेत् युतवस्त्रम् इति उच्यते युतं वस्त्रम् उत्तरीयम् अधरीयम् इति युतं वस्त्रम् इत्येवं रूपेण परन्तु एवं रूपेण अस्य युतरूपेण सिद्धिर्न भवति कस्य समवायस्य अस्य सम्बन्धस्य अस्य सम्बन्धः यत्र अस्य अयं सम्बन्धः यत्र वर्तते तयोः अयं सम्बन्धः कुत्र अस्ति रूपे एवञ्च तन्तौ अथवा वस्त्रे रूपे घटे च वर्तते रूपं घटः च युतरूपेण सिद्धो न भवति एकरूपेण सिद्ध्यति न युतम् अयुतरूपेण सिद्धं भवति अतः ययोः अयुतसिद्धयोः सम्बन्धः सः समवायः अयुतसिद्धयोः रूप द्रव्ययोः रूपवस्त्रयोः रूपघटयोः सम्बन्धः समवायः क्रिया क्रियावतोः मयि क्रिया भवति गमनरूपक्रिया तदानीम् अहं क्रियायाः आश्रयः क्रियायाः आश्रयभूते मयि क्रिया वर्तते अतः क्रिया क्रियावान् अहम् इति अनयोः आवयोः सम्बन्धः समवायः यतोहि आवां युतसिद्धौ न स्वः आवाम् अयुतसिद्धौ अहम् एवञ्च मदीया क्रिया च अतः युतसिद्धयोः सम्बन्धः अयुतसिद्धयोः सम्बन्धः समवायः इत्युक्ते नित्यसम्बन्धः समवायः अयुतसिद्धवृत्तिः यत् अयुतसिद्धं तत्र वर्तते अयं सम्बन्धः तर्हि किं नाम अयुतसिद्धम् तत् स्पष्टयति युतं सिद्धं न भवति अयुतरूपेण एकरूपेण भवति तद् अयुतरूपेण एकरूपेण कियत्पर्यन्तं भवति यत् उत्पत्तेः आरभ्य नाशपर्यन्तं घटे वस्त्रे रूपं यदा उत्पद्यते तस्मादारभ्य अस्य नाम वस्तुनः नाम वस्त्रस्य वस्त्रगतरूपसहितस्य यदा नाशो भवति तावत्पर्यन्तमपि इदं रूपम् इमं वस्त्रम् आश्रित्यैव भवति इदं वस्त्रमपि एतद् रूपम् आश्रित्यैव भवति कियत्पर्यन्तं नाशपर्यन्तमपि अतः स्पष्टयति युतसिद्धयोः सम्बन्धः समवायः का नाम अयुतसिद्धिः इति चेत् ययोर्द्वयोर्मध्ये एकमविनश्यदवस्थं द्वयोर्मध्ये एकम् अन्यतरं रूपं वा भवेत् रूपाश्रयभूतं वस्त्रं वा भवेत् एकं द्वयोर्मध्ये एकम् अविनश्यदवस्थं विनाशः यावता न भवति तावत्पर्यन्तम् अविनाशावस्थापर्यन्तम् इत्यर्थः नाम कोऽर्थः यावत्पर्यन्तं भवति तावत्पर्यन्तम् इत्यर्थः किं भवति तावत्पर्यन्तं
अपरम आश्रित्यैव भवति अपराश्रितमेवावतिष्ठते तौ द्वौ अपि अयुतसिद्धौ युतसिद्धौ न भवतः तौ द्वौ तदेव अत्र तयोः अयुतसिद्धयोः सम्बन्धः समवायः यथा उदाहरणं दर्शयति अवयवावयविनौ गुणगुणिनौ क्रियाक्रियावन्तौ जातिव्यक्ति विशेषनित्यद्रव्ये चेति अवयवः अवयविनं विहाय न भवति यावत्पर्यन्तं यदा उत्पत्तिः अभवति तावदा आरभ्य नाशपर्यन्तमपि अवयवः अवयविनम् आश्रित्यैव भवति हस्तः शरीरमाश्रित्यैव भवति चक्षुः शरीरमाश्रित्यैव भवति अविनश्यदवस्था गुणगुणिनौ गुणः गुणिनं गुणः रूपं गुणिनं वस्त्रम् आश्रित्यैव भवति क्रिया क्रियावन्तौ क्रियावान् पुरुषः क्रिया नाम कर्म तदुभयमपि अपराश्रितमेव अवतिष्ठति विशेषः नित्यद्रव्यमाश्रित्य भवति विशेषः कुत्र वर्तते नित्यद्रव्ये वर्तते नित्यद्रव्ये विशेषः केन सम्बन्धेन भवति चेत् समवायसम्बन्धेन अतः अनयोः सम्बन्धः विशेष नित्यद्रव्ययोः सम्बन्धः समवायः इति अयुतसिद्धत्वं पञ्चानां भवति इति गणना कृता अवयवावयविनौ गुणगुणिनौ क्रियाक्रियावन्तौ जातिव्यक्ति विशेषनित्यद्रव्ये चेति तत्र पश्यतु टिप्पणी आरचिता अयुतसिद्धत्वञ्च इत्थं निरूपयति पदार्थद्वयमध्ये एकः पदार्थः यदा घटः एवञ्च रूपं द्वयोर्मध्ये एकः पदार्थः घटः एकः पदार्थः रूपं किमपि वा स्वीकरोतु एकः पदार्थः यावत् न नश्येत् घटः यावत् नाशं न प्राप्नोति अथवा घटघटरूपं यावत् न नाशं प्राप्नोति तावत्पर्यन्तमपि परस्परम् एकः अपरेण विना स्थातुं न शक्नोति परस्परम् एकः अपरेण विना स्थातुं न शक्नुयात् रूपं घटं विना न शक्नोति घटः रूपं विना न तिष्ठति अन्योन्याश्रयत्वं परस्परमाश्रितौ भवतः तौ द्वौ अयुतसिद्धौ अत्र अन्योन्याश्रयः दोषः नास्ति दोषः नास्ति परस्परमाश्रित्य भवतः तौ द्वौ अयुतसिद्धौ रूपम् एवञ्च द्रव्यं घटः उभयम् द्वयोः पदार्थयोः मध्ये एकः पदार्थः अपरेण विना न स्थातुं न शक्नोति तदेव अयुतसिद्धम् अपरश्च एकेन विना स्थातुं न शक्नोति एकः अपरं विना न स्थातुं शक्नोति अपरः एकं येनं विना न स्थातुं शक्नोति रूपं घटं विना न तिष्ठति घटः रूपं विना भी न भवति हम कभी कभी कल्पना भी नहीं कर पाएंगे रूप के बिना घट कैसे घट के बिना रूप वो भी कल्पना नहीं कर पाएंगे क्यों कल्पना नहीं कर पाएंगे इसलिए कल्पना नहीं कर पाएंगे क्योंकि वैसा वस्तु है नहीं वैसा मीन्स पृथक वस्तु उसको छोड़ के नहीं रह पाता है युत नहीं अतः द्वौ अपि परस्पर आश्रितौ तयोः सम्बन्धः समवायः
अवयवावयविनोः गुणगुणिनोः क्रियाक्रियावतोः जातिव्यक्त्योः विशेषनित्यद्रव्ययोः अयुतसिद्धयोः अनयोः सम्बन्धः समवायः। मूलम् अभावः अभावश्चतुर्विधः प्रागभावः प्रध्वंसाभावोऽत्यन्ताभावोऽन्योन्याभावश्चेति। अभावे चातुर्विध्यदर्शितम् प्रागभाव प्रध्वंसभावः अन्योन्याभावः अत्यन्ताभावः अथवा अभावः द्विविधः इति वक्तुं शक्यते। संसर्गाभावः अन्योन्याभावः इति। संसर्गाभावः द्विविधः प्रागभावः प्रध्वंसाभावः अन्योन्याभावः अत्यन्ताभावः एकः इति एवं रूपेणापि विभागः शक्यः। अन्योन्याभावः एकः प्रागभाव प्रध्वंसाभावः अत्यन्ताभावः इति अभावः संसर्गाभावः त्रिविधः संसर्गाभावः त्रिविधः। अभावो नाम अस्मत्कृते प्रतीयमानेभ्यः द्रव्यादिषट्पदार्थेभ्यो भावेभ्यो भिन्नः कश्चन पदार्थः इति नैयायिकाः। न भावः अभावः अभावापेक्षया भिन्नः पदार्थः अभावः। द्रव्यादि षड्भावेभ्यो भिन्नः सः अभावः द्रव्याद्यपेक्षया यद्यपि द्रव्यम् आश्रित्येव भवति तथापि सः अभावः तु पृथग्रूपेणैव स्वीक्रियते। कथम्? अनुभवस्य आधारेण। अतः अयम् अभावपदार्थः स्वतन्त्रः पदार्थः परतन्त्रः पदार्थः। परस्य तन्त्रे आधीन्ये भवति। द्रव्यस्य आधीन्ये द्रव्याभावः द्रव्यध्वंसः द्रव्य अत्यन्ताभावः भवति। द्रव्यस्य द्रव्यं यदि स्वीक्रियते उच्यते अङ्गीक्रियते तदानीमेव तस्य अभावः वक्तुं शक्यते। घटः इति कश्चन पदार्थः स्वीकृतः तदानीमेव तस्य अभावः वक्तुं शक्यते। अतः अभावः स्वतन्त्रः पदार्थः परेण तन्त्रितो भवति। अतः अयम् अभावः परतन्त्रः अन्याधीनः। अतः दर्शयन्ति कणादगौतमयोः मते अभावः चतुर्विधः। तत्पूर्वमस्ति खलु स तु न स्वतन्त्रः पदार्थः अपि तु भावपरतन्त्रः भावज्ञानपरतन्त्रो वा। भावपरतन्त्रः भावाधीनः। भावाधीनः इति कथम् अभावः? भावः चेत् घटः घटाधीनः इति वक्तव्यम्। एवं नास्ति, भावज्ञानाधीनः। भावविषयकज्ञानं तज्ज्ञानेन अभावः वक्तुं शक्यते इति अभिप्रायः। भावं पदार्थो भवति तस्य अधीनः अभावः कथम् इत्युक्ते अभावः अस्माभिः मनसा चिन्त्यते कल्प्यते। अतः अभावस्य कृते भावविषयकज्ञानमपेक्षितम्। यन्मनसि भावपदार्थस्य ज्ञानम् आत्मनि स्वीक्रियते तस्य अभावः अत्र वक्तुं शक्यते। अतः भावज्ञानपरतन्त्रः भावपरतन्त्रः अथवा भावज्ञानपरतन्त्रः
घटज्ञानमस्ति चेत् तदभावः वक्तुं शक्यते, दर्शयितुं शक्यते। अतः स्पष्टयन्ति भावपरतन्त्रः भावज्ञानपरतन्त्रो वा भावपदार्थानां स्वरूपेणैव अभावस्य स्वरूपं नियमितं भवति। भावपदार्थस्य स्वरूपेणैव नाम घटपदार्थः, रूपपदार्थः, वस्त्रपदार्थः इत्यादि पदार्थस्य आधीन्ये एव अभावः भवति। तस्य अभावस्य स्वरूपमपि तेनैव आधारेण नियमितं भवति। भावपदार्थानां न तु स्वतः इति भावः। भावपदार्थस्य आधारेणैव अभावस्य स्वरूपं निश्चितं भवति। स्वतन्त्ररूपेण अभावस्य स्वरूपं किमपि वक्तुं न शक्यते इत्यभिप्रायः। सिद्धमेव न भवति इत्यभिप्रायः। अतः भावपदार्थस्य स्वरूपनिर्णयः अभावपदार्थस्वरूपनिरूपणाधीनः, न तु स्वतः। कथं भावपदार्थः घटः पटः कोऽपि तस्य अभावः, तस्य ध्वंसः, तस्य अत्यन्ताभावः इत्येव वक्तुं शक्यते। घटस्य ध्वंसः, घटस्य प्रागभावः, घटस्य अत्यन्ताभावः, घटपटयोः अन्योन्याभावः इति प्रतियोगिरूपेण यं कमपि वस्तु उपादाय तदाधारेणैव अभावः निश्चेतुं शक्यः, नियमयितुं शक्यः। न तु स्वतः एव यथा घटाभावः पटाभावः इत्येव अभावस्य प्रतीतिविषयत्वम् स्वतन्त्ररूपेण न इत्यभिप्रायः। तत् पैराग्राफ् पठतु, बोधो भवति वा पश्यतु। अभावो नाम असंस्कृते प्रतीयमानेभ्यः अस्मत्कृते अभावो नाम अस्मत्कृते प्रतीयमानेभ्यः द्रव्यादिषट्पदार्थेभ्यो भावेभ्यो भिन्नः कश्चन पदार्थः इति नैयायिकाः वदन्ति। स तु न स्वतन्त्रः पदार्थः अपितु भावपरतन्त्रो भावज्ञानपरतन्त्रो वा। भावपदार्थानां स्वरूपेणैव अभावस्य स्वरूपं निरूपितं भवति, न तु स्वतः नियमितं भवति, न तु स्वतः इति भावः। यतः घटाभावः पटाभावः इत्येव अभावस्य प्रतीतिविषयत्वम् अस्ति। अभावभेदनिरूपणम्। अभावे भेदः उक्तं खलु पूर्वमेव। संसर्गाभावः अन्योन्याभावः इति, एवं संसर्गाभावः त्रिविधः इति तदेव दर्शयति। कणादगौतमयोर्मते मते अभावः चतुर्विधः। संसर्गाभावः त्रिविधः, अत्यन्ताभावः एकविधः, आहत्य चतुर्विधः। अभावः प्राधान्येन द्विविधः। संसर्गाभावः अन्योन्याभावश्चेति तत्तु तदपि पूर्वं प्रोक्तम्। तत्र संसर्गाभावः त्रिविधः, प्रागभावः, ध्वंसाभावः, अत्यन्ताभावश्चेति। एवञ्च अभावः समुदितस्वरूपेण चतुर्विधः। त्रिविधः एषः, चतुर्थः सः अन्योन्याभावः। प्रागभाव प्रध्वंसाभावौ अनित्यौ, अन्योन्याभावात्यन्ताभावौ नित्यौ। पश्यन् अनादिः शान्तः प्रागभावः, सादिः अनन्तः ध्वंसः। यस्य आदिर्न अस्ति परन्तु अन्तो नास्ति सः ध्वंसः। यस्य अन्तो वर्तते
आदिर् नास्ति। आदिर् नास्ति, सः प्रागभावः। पुनः एक उत्पत्तेः पूर्वं कार्यस्य उत्पत्त्यनन्तरं कार्यस्य, कार्यस्य उत्पत्तेः पूर्वं प्रागभावः, कार्योत्पत्तेः अनन्तरं प्रागभावः, सारी प्रध्वंसाभावः। ओहो। अनादित्वे सति सान्तत्वं प्रागभावत्वं, सादित्ये सति अनन्तत्वं प्रध्वंसाभावत्वम्। अनादिः शान्तः, प्रागभावस्य कृते आदिर्नास्ति। यदा घटः उत्पन्नः तदानीं प्रागभावः नष्टः। अतः अनादिः शान्तः इत्युक्तम्। स एव प्रागभावो भवति। यस्य आदिर्नास्ति अन्तस्तु अस्ति सः प्रागभावः। यस्य आदिर्नास्ति अन्तस्तु अस्ति सः प्रागभावः। भविष्यतीति प्रतीतिविषयः प्रागभावः। तत्र प्रध्वंसाभावः इत्यस्य एकं वाक्यम् आगच्छेत्, तत् तत्र त्यक्तम्। यस्य आदिरस्ति अन्तो नास्ति सः प्रध्वंसाभावः, तदपि तत्र वक्तव्यम्। यथा घटध्वंसः, घटो नष्टः, घटस्य नाशः इत्यर्थः। ध्वंसस्य उत्पत्तिर्न भवति, प्रागभावस्य उत्पत्तिर्न भवति, नाशो भवति। ध्वंसस्य नाशो न भवति, उत्पत्तिर्वर्तते इत्यर्थः। तर्हि अत्यन्ताभावः कः, अन्योन्याभावः कः? अत्यन्ताभावः सः भवति यः भविष्यति इति प्रतीतिगोचरः। सारी, हाँ, भविष्यति इति प्रतीतिगोचरः प्रागभावः। यथा घटोत्पत्तेः प्राक् घटः भविष्यति इति प्रतीतिः भवति। एवमेव घटोध्वस्तः इति प्रतीतिः भवति चेत् सः ध्वंसस्य। परन्तु अन्योन्याभावः इति यो वर्तते सः विलक्षणः, परस्परमभावः। नाम घटः पटो न, पटः घटो न, अहं भवान् न, भवान् अहं न, सः परस्परम् अभावः, स एव अन्योन्याभावः। घटोत्पत्तेः प्राक् निखिलकारणसत्त्व दशायां घटो भविष्यति इति प्रतीतिः। घटो भविष्यति इति प्रतीतिः यत्र भवति तत्र अयं प्रागभावः भवति। नाम कुलालः अपि अस्ति, मृत्तिका अपि वर्तते, चक्रमपि वर्तते, जलं सलिलमपि वर्तते, सर्वसकलसाधनसम्पत्तिरस्ति, परन्तु घटः नोत्पन्नः। तत्र भविष्यति इति प्रत्ययेन घटाभावस्य ध्वंसो भवितुमर्हति। घटस्य घटस्य तत्र आविष्कारः भवति। चुपचाप ध्वंसः इति चेत् तदानीं घटोध्वस्तः इति प्रतीतिः, पटोध्वस्तः इति प्रतीतिः। अत्यन्ताभावः कः चेत् सः नित्यसंसर्गाभावः।
नित्यं संसर्गेण घटो नास्ति इति उच्यते। घटो नास्ति इति केवलं भवति चेत् सः संसर्गाभावः। सः संसर्गाभावः कीदृशः चेत् अत्यन्ताभावरूपः। नित्यम् अत्यन्ताभावः भवति चेत् सः नित्यसंसर्गाभावः। यथा घटोध्वस्तः पटोध्वस्तः इति अत्यन्ताभावः चेत् नित्यसंसर्गाभावत्वं यस्य संसर्गाभावस्य उत्पत्तिर्नास्ति विनाशोऽपि नास्ति सः अत्यन्ताभावः। उत्पत्तिरपि नास्ति विनाशोऽपि नास्ति एतस्य तादृशः अभावः नित्य विद्यमानः अभावः। नित्यं विद्यमानः अभावः चेत् कोऽर्थः प्रतियोगी सत्त्वदशायामपि सः अभावः भवति। अतः वदन्ति यथा घटः अत्यन्तश्चासौ अभावश्चेति अत्यन्ताभावः यस्य अभावस्य अभावः कदापि न वर्तते सः अत्यन्ताभावः। यस्य अभावस्य अभावः कदापि न वर्तते अभावस्य अभावः इति चेत् भावः इत्यर्थः। यस्य अभावस्य अभावः घटस्य अभावस्य अभावः इति चेत् घटः अस्ति इत्यर्थः। घटः अस्ति पश्यतु अभावस्य अभावः कदापि न भवति। यथा गगने वायौ वा रूपाभावः। गगने रूपं नास्ति वायौ रूपं नास्ति वायौ रूपाभावः अत्यन्ताभावः गगने रूपाभावः अत्यन्ताभावः। गगनं में तु शब्द एव भवति खलु वायौ तु स्पर्शे एव भवति न तु रूपम्। कालत्रयेऽपि वर्तते अतः एषः अभावः त्रैकालिकः अभावः। त्रैकालिकत्वात् सः अत्यन्ताभावः। त्रैकालिकत्वात् नाम त्रिषु कालेषु भवति। गगने रूपं पूर्वमपि नासीत् इदानीमपि नास्ति अग्रेपि न भविष्यति। वायौ रूपमपि एवं खलु अत्यन्ताभावः इति चेत् नास्ति इति प्रतीतिगोचरः। तत्र भविष्यति इति प्रतीतिरपि न भवति ध्वस्तः इति प्रतीतिः अपि न भवति। अत्यन्ताभावे नास्ति इति प्रतीतिः भवति। अत्यन्ताभावस्य नास्ति इति प्रतीतिविषयत्वं यथा घटो नास्ति पटो नास्ति इत्यादि रूपम् अन्योन्याभावः परस्पराभावः घटः पटो न पटः घटो न। पटे घटस्य आवृत्तित्वं घटे पटस्य आवृत्तित्वं नास्ति। पटे घटो न भवति खलु यथा पटे घटाभावः घटे पटाभावः परस्परमभावः अन्योन्याभावः। घटे पटत्वं नास्ति पटे घटत्वं नास्ति। घटे पटो नास्ति घटः पटो न भवति अतः घटः पटो न भवति पटः घटो न भवति। तत्र घटानुयोगिकः पटप्रतियोगिकः अभावः घटे पटाभावः इत्युच्यते चेत् घटप्रतियोगिकः पटानुयोगिकः अभावः। पटे घटो नास्ति चेत् पटप्रतियोगिकः घटानुयोगिकः अभावः।
परस्परम अभावः अन्योन्याभावः। घटो पटो न इति प्रतीतौ अभावः पटानुयोगिकः घट प्रतियोगिकश्च। पटो घटो न तथा घटः अनुयोगी भवति, पटः प्रतियोगी भवति। एवं घटपटयोः उभयोः अपि परस्पर प्रतियोगित्वानुयोगित्व संभवात्। घटे पटः नास्ति, पटेपि घटः नास्ति। पटः घटो न यथा तथा घटः अपि पटो न। परस्पर अनुयोगिकं परस्पर प्रतियोगिकं च भवतीति यत् यथा घटः पटो न इति। एवं घटपटयोः उभयोः अपि परस्पर प्रतियोगित्वानुयोगित्व सम्भवति। घटः पटो न इति चेत् तदानीं घटे पटस्य अवर्तित्वं। घटः पटो न इति चेत् तदानीं पटे घटस्य आवर्तित्वम्। अतः परस्परम अभावः परस्परं प्रतियोगी नियोगी च भवति। परस्पर प्रतियोगित्व अनियोगित्व संभवात् अयम् अभावः अन्योन्याभावः भेदः इत्युच्यते अथवा भिन्नत्वम् इत्युच्यते। नाम घटे पटभेदः अस्ति, पटे घटभेदः वर्तते इत्यर्थः। घटः पटो न इति निषेधस्य अभावः अपि अर्थः, भेदः अपि अर्थः। अतः अन्योन्याभावः इति चेत् भेदः भिन्नत्वम्। अतः अयम् अभावः अन्योन्याभावः भेदः भिन्नत्वम् इति व्यवह्रियते। एवं एषः अभावपदार्थः तस्य स्थूलरूपेण किञ्चित् परिचयः, कश्चन परिचयः अपि अत्र दत्तः इति आहत्य अस्मिन् पञ्चमे पाठे सप्तपदार्थानां स्वरूपनिरूपणादिकं कृतम्। तदग्रे षष्ठः पाठः, तत्पूर्वम् अभ्यासः। तदभ्यासम् एकवारम् अद्य कृत्वा आगच्छतु। श्वः अभ्यासं पूर्णरूपेण अत्र भवता यावत् कृतं तावत् अत्रैव उपपाद्य यत्र सन्देहो भवति तत् सन्देहमपि परिहृत्य अग्रे सरामः। ओके? राधे कृष्ण। जय श्रीमन्नारायण। अर्थाचा ಇದು ಒಂದು ನಿಮಿಷ ಆಫ್ பண்ணிடுறேன். सेव पन क्या होता है?